अतः अनेकेषां शास्त्राणाम् अनेकेषां विषयाणां तत्र अवसरः प्रदीयते अध्ययनस्य। सम्प्रति ये अस्माकं श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिचराः सन्ति, साहित्यशास्त्रस्य नितान्तं निष्णाताः मनीषिणः। ते प्रार्थ्यन्ते यद् तेषाम् उद्बोधनं तत्र अमुं विषयम् अवलम्ब्य भविष्यति। श्रद्धेयः प्रोफेसर रमेश कुमार पांडे महाभागाः, कुलपतिचराः श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। परमादरणीयाः अस्माकम् अस्य सत्रस्य अध्यक्षाः बहुविशेषण विशिष्टाः सर्वेपि विद्वांसः अत्र उपस्थिताः प्रणम्याः। अस्माकम् अस्मिन् सभागारेपि कुलपतयः, पूर्वकुलपतयः, भविष्यत्कुलपतयः सर्वेपि प्रणम्याः। तन्त्रेण सर्वान् प्रणम्य स्वकीयं वक्तव्यम् उपस्थापयामि। अस्माकं कार्यम् अत्यन्तं सरलं जातम् अस्ति। यतोहि प्रथमं तावत् साहित्यशास्त्रम् अधिकृत्य, प्रणमामि महोदय, प्रथमं साहित्यशास्त्रम् अधिकृत्य अस्माकम् अग्रजाः बहु उक्तवन्तः साहित्ये कथम् अन्येषां शास्त्राणां प्रभावः। अन्यत् पुनः या भूमिका निर्मिता अस्माकं प्रोफेसर् सुदेश्वर महाभागा, औचित्यं किमस्ति, इदानीम् अस्माकं राष्ट्रीयशिक्षानीतिः या वर्तते तस्याः वस्तुतः अनुगमनं करणीयमस्ति। कथं तावत् तया नीत्या अस्माभिः प्रवर्तितव्यं वर्तते। अस्माकं या भारतीया परम्परा वर्तते वस्तुतः तस्याः परम्परायाः बहुशः तत्र उल्लेखः वर्तते। अहं स्मरामि काश्याम् एकः कश्चित् पण्डितः अत्यन्तं विश्रुतः गंगाधर शास्त्री तैलङ्गः इति, कश्चित् तं पृष्टवान् यत् भवन्तः षट्शास्त्रेषु पण्डिताः इति श्रूयते। तदानीं ते उक्तवन्तः प्रवादमात्रम् एतत्, न कोऽपि षट्शास्त्रेषु पाण्डित्यं धारयितुं समर्थः। अहं तु केवलं काव्यशास्त्रः अधीतः, न केवलं न शास्त्रम्, एकः ग्रन्थः काव्यशास्त्रः अधीतः। तस्य सम्यक् बोधनार्थं पठिताः निखिलोपि वेदाः, चत्वारो वेदाः, वेदांगानि, वेदाधारितशास्त्राणि, पुराणानि, तन्माध्यमेनैव तन्मुखेनैव काव्यप्रकाशः किञ्चित् मया ज्ञातः। तर्हि एकस्य शास्त्रस्य अध्ययनार्थं सर्वेषां शास्त्राणां कथम् उपयोगिता भवति तेषाम् अनेन खलु प्रकरणेन ज्ञायते। अहं स्मरामि वाग्भट्टस्य एकं पद्यम् इदानीं, द्वे वर्त्मनि गिरो देव्याः शास्त्रञ्च कविकर्म च प्रज्ञोपात्तं तयोराद्यं प्रतिभोद्भव मन्तिमम्। अर्थात केचन तावत् एवं विधा भवन्ति जे प्रज्ञावन्तः भवन्ति, ते शास्त्रे निपुणाः भवन्ति, किन्तु प्रतिभावन्तः जे भवन्ति ते काव्यकर्मणि निपुणाः भवन्ति। सा प्रज्ञा एव प्रतिभारूपेण भवति। सा प्रज्ञा का भवति तदपि तत्र तेनैव व्याख्यातम् अस्ति। अतीत स्मृतिरतीत विषया, स्मृति प्रथमं स्मृतिरतीत विषया मतिरागामि गोचरा बुद्धिस्तात्कालिकी गेया प्रज्ञा त्रैकालिकी मता। अर्थात एतासां त्रयाणां तत् समाहारः भवति। स्मृतेः अपि मते अपि स्मृतिवान् यः भवति सः सम्यक् पूर्ववर्तिनाम् आचार्याणां सिद्धान्तान् स्मरति। यदा अस्माकं महामुनिः पतञ्जलिः महाभाष्यं करोति, यदि पाणिनेः सूत्राणि एव न स्मरति कथं महाभाष्यं कर्तुं शक्नोति। तर्हि पूर्वाचार्याणां सिद्धान्तान् सम्यक् स्मृत्वा तदग्रे कार्यं करणीयं भवति। अतएव स्मृतेः अत्यन्तम् अपेक्षा भवति। मतिरागामि गोचरा, आगामी गोचरा या बुद्धि भवति सा मति इति उच्यते। मतिमान् अयम्, अर्थात विजनरी जः कश्चित् भवति स सम्यक् तावत् भविष्यत् काले किम् अपेक्षितं वर्तते एतदपि ज्ञात्वा अग्रे सरति। स्मृतिरतीति विषया मतिरागामि गोचरा बुद्धिस्तात्कालिकी गेया। यदि काचित् समस्या तत्क्षणमेव समाधेया अस्ति तदानीं बुद्धिः प्रसरति।
एतासां त्रयाणां यदा समाहारः भवति तदानीं सा प्रज्ञा भवति। ये प्रज्ञावन्तः भवन्ति ते तावत् पण्डिताः भवन्ति, शास्त्रेषु नदीषणा भवन्ति, किन्तु सा एव प्रज्ञा यदा नवनवोत्कर्षशालिनी भवति तदानीं प्रतिभा भवति इति तेषामेव सिद्धान्तः। तामेव सिद्धान्तम् अनुरुध्य तावत् अस्माकं साहित्यशास्त्रं प्रवर्तते, काव्यञ्च प्रवर्तते। अस्माकं तावत् भर्तृहरिणा उक्तम् अस्ति, प्रज्ञा विवेकं लभते भिन्नैरागमदर्शनैः, कियद्वा शक्यमुन्नेतुं स्वतर्कमनुधावता। तर्हि सा प्रज्ञापि एकाकिनी यदि वर्तते तर्हि शास्त्रे तस्याः कमपि विशिष्टः कश्चन प्रभावः न भवति। अतएव प्रज्ञा विवेकं, विवेकः तत्र अपेक्षितः भवति। प्रज्ञा विवेकं लभते भिन्नैरागमदर्शनैः, तर्हि भिन्नानाम् आगमानां शास्त्राणाम् अध्ययनम् अपेक्षितं भवति। एतादृशी अस्माकं प्राचीना परम्परा। तत्रैव अस्माकं भर्तृहरिः कथयति, अनुपासित वृद्धानां विद्या नाति प्रसीदति। अनुपासित वृद्धानां, वृद्धा कथनेन किं तात्पर्यं, यैः तावत् सर्वाणि शास्त्राणि अधीतानि सन्ति ते वृद्धाः, ज्ञानवृद्धाः। वयोवृद्धाः अपि, यतोहि अनुभवेनापि बहु ज्ञानं भवति। यद्यपि काव्यप्रकाशस्य ध्वन्यालोकस्य बहुधा उल्लेखः कृतः अस्माकं मित्रवर्यैः, यत् काव्यस्य हेतु निर्वचन समय मम्मटः वदति शक्तिर्निपुणता लोकशास्त्र काव्याद्यवेक्षणी काव्याद्यवेक्षणात् काव्यज्ञ शिक्षाभ्यास इति हेतुस्तदुद्भवे। तदानीं शक्तिः माने हेतुत्रयं, किन्तु तत्र माने त्रयाणां हेतूनाम् एकत्वं तत्र, अतः हे हेतु इति एकवचनं तत्र प्रयुक्तं। तर्हि शक्तिः अर्थात् प्रतिभा यावती माने यावत् मात्रात्मिका प्रतिभा अपेक्षिता अस्ति तावन् मात्रात्मिका निपुणता अपि, और सा च निपुणता द्विविधा भवति। एका भवति लोकगता निपुणता, अपरा भवति शास्त्र। तदानीं शक्तिर्निपुणता लोकशास्त्र काव्याद्यवेक्षणात्, तो लोक निपुणता शास्त्र निपुणता उभयात्मिका या निपुणता सा अपेक्षिता भवति। अर्थात् न केवलं शास्त्राणां, बहुशास्त्राणां तत्र अपेक्षा भवति, अपितु लोकाचाराणाम् अपि अपेक्षा भवति। अस्माकं शिक्षायां, संस्कृत शिक्षायां विशेषतः श्लोक शब्दः, अत्र श्लोक शब्दे लकारः यः वर्तते तु लकारस्तु वस्तुतः लोकोपक्षकः, लोकस्य प्रतीकात्मभूतः, प्रतीकभूतः। लकारः लोकस्य प्रतीकभूतः, लोकस्य ज्ञापकः, लोकज्ञापकः इति वक्तुं शक्यते। यदि लोकज्ञापकः लकारः श्लोकाद् रहितः भवति तदानीं श्लोकस्तु शोक एव भवति। तादृशः कश्चन सम्बन्धः लोकस्य वर्तते श्लोकेन सह। अतएव एतेषां शास्त्राणाम् अध्ययने सर्वेषां तावत् शास्त्राणाम् अपेक्षा भवति। अस्माकं तावत् अस्ति राजशेखरः, तत्र कविराजः राजशेखरः, स भिन्नं किमपि मार्गं प्रदर्शयति शास्त्राध्ययने। स कथयति, प्रथमं तावत् चाणक्यस्य सिद्धान्तम् उपस्थापयति। आन्वीक्षिकी त्रयी वार्ता दण्डिनीतिश्चतस्रः विद्याः, पंचमी साहित्य विद्येति यायावरीयः। यायावरीय नाम्ना सखियं सिद्धान्तम् उपस्थापयति। और सा च पंचमी विद्या या विद्या वर्तते सा ही चतस्रीणां विद्यानां निष्यन्दः। अर्थात सर्वेषां शास्त्राणां माध्यमेन यत् रचितं काव्यम् अस्ति, यत् साहित्यशास्त्रं वर्तते, तस्य तावत् निष्यन्द तद् भवति निष्यन्दरूपः सर्वेषां शास्त्राणाम्। अनेन प्रकारेण अस्माकं तावत् इयं या परम्परा वर्तते, यत्र बहूनां शास्त्राणाम् अध्ययनेनैव एकस्य कस्यापि शास्त्रस्य प्रकाशः भवति, विकासः भवति, सा परम्परा अवश्यमेव रक्षणीया। अस्माकं नीतिकारैः वस्तुतः तामेव परम्परां, यथा भवद्भिः उक्तं नालन्दा, तत्र अस्माकम् एवमस्ति, अस्माभिः पुनः नालन्दा करणीया अस्ति, अस्माभिः पुनः तक्षशिला करणीया अस्ति। एतादृशः कश्चन उद्घोषः तस्मिन् समये अस्माकं ये तावत् शिक्षानीति सदसि आसन् सदस्याः ते उक्तवन्तः। कथं कर्तुं शक्नुवन्ति? वस्तुतः अस्माकं ये इमे विश्वविद्यालयाः सन्ति, पारम्परिकाः विश्वविद्यालयाः सन्ति, तेषाम् एतत् दायित्वम् अस्ति।
अस्माकं परम्परायाः संरक्षणार्थं। तर्हि वस्तुतः बहुशास्त्राणाम् अध्ययनम् एतत् उत्तमः शब्दः। बहुविषयाणाम् और बहुविषयकता एतत् तथा न प्रतिभाति। यतोहि गीतायाम् उक्तम् अस्ति, यः शास्त्रविधिमुत्सृज्य विद्यते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। अस्माकं मूलं प्रयोजनं किम् अस्ति? परागतिः। सा विद्या या विमुक्तये तो मुक्तिः अस्ति, सा परागतिः अपि न प्राप्यते और सुखमपि न प्राप्यते, न सच सिद्धिः प्राप्यते। तर्हि शास्त्रमेव अस्माकं सर्वम् अस्ति। एकस्य शास्त्रस्य कृते अन्येषां सर्वेषां शास्त्राणाम् अध्ययनं योगदानम् अत्यन्तम् अपेक्षितं भवति। अस्माकं पितामहचरणैः बहुधा उक्तं, मया श्रुतमपि। तैः उक्तं क्षणादूर्ध्वम् अतार्किकाः, ये तार्किकाः भवन्ति नैयायिकाः, तेषां कृते निरन्तरं न्यायशास्त्रे प्रवृत्तिः अपेक्षिता भवति। तर्हि क्षणादूर्ध्वं यदि क्षणमात्रमपि न्यायशास्त्रात् ते विचलिताः भवन्ति तदानीं न्यायशास्त्रं गतमेव। तथैव पक्षादूर्ध्वम् अवैयाकरणाः, यदि वैयाकरणैः एकस्मिन् पक्षे मूलभूतस्य ग्रन्थस्य तावत् आवृत्तिः न कृता तदानीं तेषां व्याकरणशास्त्रमपि गच्छति। एतादृशः अध्यवसायः अस्माकं परम्परायाम् अपेक्षितं वर्तते। तर्हि एकस्मिन् शास्त्रेपि इदानीं ये छात्राः सन्ति तेषां कीदृशी प्रवृत्तिः जानन्ति भवन्तः? यदि एतेषां सर्वेषां शास्त्राणां मिलित्वा किमपि अध्ययनं कर्तुं तेषां कृते कल्पना क्रियते, अहो भारः महान् कवे नैव छात्रस्य इति वक्तुं शक्यते। तथापि करणीयमस्ति, यतोहि परम्परायाः रक्षणं तु करणीयमेव अस्ति। एतदेव उक्त्वा बहु अत्र कथितमस्ति अस्माकं मित्रैः, अहं किमपि अधिकं न वच्मि, स्वकीयां वाचम् अत्रैव उपसंहरामि। नमस्करोमि, धन्यवादः।